श्रीगुरुभ्यो नमः। अथ श्रीवेदव्यासाष्टकम्। श्रीकरं समस्तसद्गुणाकरं परात्परं सारसासनेश्वरेन्द्रवन्द्यपादपुष्करं पादसेवकौगकामितार्थदानतत्परं व्यासरूपिणं हरिं भजेऽब्धवर्णसुन्दरम्। मन्दहासशोभितास्य पङ्कजं मुनीश्वरं शोभनाभयप्रबोधधारणोल्लसत्करं रत्नहारकुण्डलादिभूषणप्रभासुरं व्यासरूपिणं हरिं भजेऽब्धवर्णसुन्दरम्। पीतवाससंभ्रमानिवासचारुवक्षसम् अम्बुजातपत्रनेत्रमञ्जुलं सुवाससं वेदवेद्यनेकचित्रसच्चरित्रमीश्वरं व्यासरूपिणं हरिं भजेऽब्धवर्णसुन्दरम्। मध्वरत्सरोजवासिनं जटाकलापिनं नाथहीननायकं विहङ्गनाथवाहनं वेदसारपारगं स्वभक्तदुःखसंहरं व्यासरूपिणं हरिं भजेऽब्धवर्णसुन्दरम्। ब्रह्मसूत्रकारिणं समस्तविश्वकारणं द्वैतवादमण्डनप्रवीणविष्णुरूपिणम् आदिमध्यनाशदोषशून्यविग्रहं परं व्यासरूपिणं हरिं भजेऽब्धवर्णसुन्दरम्। अद्वयान्धकारवारनाशकारकारणं वासवीसुतं दयाकरं निरस्तदूषणं कोटिचन्द्रकान्तिराजिताननं मनोहरं व्यासरूपिणं हरिं भजेऽब्धवर्णसुन्दरम्। पूर्णसत्पुराणकारणं जगद्विलक्षणं शास्त्रषट्कसारतत्त्वचिन्तकं विचक्षणं भक्तवर्यभक्तिज्ञानगम्यसौख्यसागरं व्यासरूपिणं हरिं भजेऽब्धवर्णसुन्दरम्। रम्यरत्नमण्डपस्थयोगपीठसंस्थितं कादिशीमठीयमस्करीन्द्रवृन्दपूजितं पादपद्मदासकाङ्क्षितार्थदानसागरं व्यासरूपिणं हरिं भजेऽब्धवर्णसुन्दरम्। व्यासाष्टकं पठति भक्तिपुरःसरं यः प्राप्नोति सर्वपुरुषार्थमपीह शीघ्रम्। काशीमठीयभुवनेन्द्रयतीन्द्रपाद राजीवशिष्यवरदेन्द्रयतिप्रणीतम् इति श्रीमद्वरदेन्द्रतीर्थकृतं श्रीवेदव्यासाष्टकं सम्पूर्णम्। श्रीकृष्णार्पणमस्तु।